हरि ओम शुभोदयं नमस्काराः स्वागतं सर्वेषाम् अस्माकं गीता संस्कृत पाठशालायाः प्रारंभ पूजा कार्यक्रमे welcome you all to the inaugural puja function of our Gita Samskrita Pathashala. आदौ दीपाराधनम् ॐ दीप्यस्वजातवेदो भक्तान् निरुतिमपा वशो माव अजीवनं गरिशो दिशा दीपाराधनमुहूर्तस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत आनुभूय फलसिद्धिरस्तु। गणानां गणपतिं हवामहे कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोतिभिस्सीदसादनम् नमो देवी सरस्वती वाजिनीवती धीनामधिप्रियवतु श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरि ओम्। ॐ ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपकृतं कृत्तम् श्रेयो वसीयहायत्सम्भूतं भूतम् चित्रः केतुः प्रभानाभां सम्भावनम् ज्योतिष्मागुस्तेजस्मानादपग्रुस्तपन्नभितपन्नो रोचनो रोचमानः शोभनः शोभमानः कल्याणः दर्शा दृष्टा दर्शता विश्वरूपा सुदर्शना आप्यायमानाप्यायमानाप्यायासु नृतेरा आपूर्यमाणा प्रजते आपो प्रदातानन्दो मोदप्रदः आवेशयन् वेशयन् हरिः ओम्। दीपाराधनमुहूर्तस्तु मुहूर्तोऽस्तु दीपदेव्यै नमः। नमस्कारान् समर्पयामि। सरस्वत्याः महत्वेन चतुर्दश संवत्सर प्राप्तौ वयं सर्वेषां कृते अभिनन्दनं करोमि। सर्वे संस्कृत भाषायां विलसन्तु। संस्कृत भाषायाः महत्त्वम् अतीतं वर्तते। वेदशास्त्र पुराणादि काव्य नाटकादि सर्वाण्यपि अस्यां भाषायामेव विराजन्ते। संस्कृतिः संस्कृतश्च अभ्यसितुं वयं जीवन विधाने एवं प्रवर्तयामः इति अन्वशोचन् प्रवर्तयितुं भाषा एव अनुसर्तव्या। मुख्यतः रघुवर्मा महोदयाः अस्मिन्
शुश्रूषमाणे भाषायां 14 वर्ष प्रारभ्य अवसरे अहम् आनन्दम् अनुभवामि। सर्वेषां कृते अपि एतां सरणिम् अनुसृत्य सर्वे अग्रे सरन्तु इति आशासे। किञ्चित् अहं क्षमां प्रार्थये। अर्थो नावगच्छति मम एषा दूरवाणी प्रयत्नः विफलः भविष्यति। शब्दध्वन्याम् एव सर्वेषाम् आशिषं ददामि। सर्वे अग्रे सरन्तु। अहमपि किञ्चित् स्थानं स्थास्यामि। सूर्यकुमारी महोदयीम् अपि अहं सादरम् अभिनन्दयामि। सर्वेषां कृते, छात्राणां कृते सरस्वत्याः समुल्लसितं भवन्तु इति आशासे। धन्यवादाः महोदय। धन्यवादः महोदय। धन्यवादाः महदेव श्रीनाथ शर्मा सोदरेभ्यः इति बहुवचनप्रयोगं करोमि। सोदरेभ्यः, संस्कृत सोदरेभ्यः, संस्कृत प्रेमिभ्यः, अस्माकं बहुकाल प्रियमित्रेभ्यः, अधीत शास्त्रेभ्यः, अस्मान् बहु वर्षेभ्यः एवं पूजा कार्यक्रमेषु आशीर्वचनैः अस्मान् पुनीतान् कृतवद्भ्यः, कुर्वद्भ्यः, करिष्यद्भ्यः, सोदरेभ्यः भवद्भ्यः कृतज्ञता वचनानि वदामि। अस्माकं सौभाग्यम् एतत्। धन्यवादाः। इदानीं वयं कार्यक्रमम् आरभामहे। नमस्कारः महोदय। नमस्कारः महोदय। अभिनन्दनं करोमि भवद्भ्यः। यः कोऽपि संस्कृतभाषा प्रचाराय नियुक्ताः सन्तः भवन्तः अतिनितरामपि अग्रे सरन्तीति अहम् आशासे। भारतवर्षे अपि एतादृशः मनीषया अग्रे सर्तुं यः केऽपि च समर्थः नासीत्। भवतः अमेरिका मध्ये समयव्यग्रोऽपि भवन्तः संस्कृतभाषायाः अभिवृद्धिं करिष्यन्तः इति श्रुत्वा वयं सर्वेपि आनन्दम् अनुभवामि। अग्रे सरन्तु भवतः। धन्यवादाः महोदय। इदानीं मया यत् उक्तं तत् श्रुतं वा? श्रुतं, सर्वमपि श्रुतं। धन्यवादाः। अस्माकं सौभाग्यमस्ति भवताम् आशीर्वचनैः अग्रे सरेम। धन्यवादाः। वेदपुरुषसान्निध्यं भविष्यति इति। अस्माकं सौभाग्यं संस्कृतं पठितुं, संस्कृतं पाठयितुं, संस्कृतं वक्तुं, श्रोतुं च अस्माकं पूर्वजन्म कृत पुण्यफलमेव इति मन्ये। धन्यवादाः। So everybody, these are we call some Sanskrit brothers, Srinatha Sharma Garu and Mahadeva Sharma Garu. They are not just pandits and archakas. They do that. They do all those things. They are also PhD in Sanskritam.
you won't find a PhD in Sanskritam these days. So they are really, they have studied Vedas and Vedangas, and we are blessed to be associated with the Saraswati Putra Udvav, right? So literally Saraswati Matuhu Putra. So we are really blessed from the beginning of the Pathashala since 2013. For the beginning, they have been blessing us every year, not only every year in the beginning, throughout. So we are really blessed. ధన్యవాదాः. ధన్యవాదాలు మహోదయ.